सदादये निगोदासस्ति बर्हिषि सन्नो देवीरभिष्टज आपो भवन्तु पीतये संजोरभिश्रवन्तु नः मेधा देवी जुषमाना आगात् दिस्वाची भद्रा सुमनश्चमाना त्वजाजुष्टानुदमाना दुरुक्तान् बृहत्पदेम विदते सुवीराः त्वजाजुष्टऋषिर्भवति देवि त्वजा ब्रह्मा गदश्रीरुधत्वजा त्वजाजुष्टच्छिद्रं भिन्दते वसुषाणो जुजस्वद्भविनो न मेते मेतां म इन्द्रो ददातु मेतां देवी सरस्वती मेतां मे अश्विना भुवावादत्तां पुष्करश्रया अप्सरासु जया मेधा गन्धर्वेषु जन्मनः सामां मेधा सरस्वती सामां मेधासुरभिर्जुषता विस्वाहा आमां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगधीजगम्या ऊर्ध्व मङ्गलं लोकनाथाय कार्तिकेयाय मङ्गलम् ॐ विश्वं दर्पणदृश्यमाननगरी तुल्यं निजां दर्कधम् पश्यन्नात्मनि मायया बहुरिवोत् भूतं यथा निद्रया यत्साक्षात् गुरुदे प्रबोधसमये स्वात्मानमेवाक्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये ॐ श्रीमेधादक्षिणामूर्तये नमः ओं श्री महागणाधिपतये नमः ओं श्री वल्लीदेवसेना समेत शिवसुब्रह्मण्यस्वामिने नमो नमः इति प्रणम्य यजमानसङ्कल्पं कुर्यात् भूतिर्भूतिरैश्वर्यम् अणिमादिगुणाधयः अणिमा महिमा चैव लघिमा घरिमा ददा प्राप्तिप्रागाम्यमीसिध्वं वसिध्वं चाष्टसिद्धयः दद्धे स्वासीनः दद्भाण्डारजमानः तथेलवघ्नं सुदिनं ददेव ताराबलं चन्द्रबलं ददेव विद्याबलं दैवबलं ददेव गौरीपदेः अङ्घ्रिजुगमस्मरामि ॐ गम्भीरेशाय नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत् परमेश्वराज्ञया परमेश्वरी प्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलौयुगे प्रथमे पादे यम्भूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्तमाने व्यपकारिके प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीदुर्मुखनामसंवत्सरे उत्तरायणे मीनमासे शुक्लपक्षे अद्यवासरः गुरुवासरयुक्तायां शुभयोः शुभहरण शुभमुहूर्त एवं अस्मिन्नालये धर्मपरिपालन भक्तजनानां श्री वल्लीदेवसेना समेत शिवसुब्रह्मण्येश्वरस्वामिन् मनोभाञ्जित भक्तजनानाम् अस्मिन्नालये आस्तिक भक्तजनानाम् अस्मिन् ग्रामे वसनानां भक्तकोटि महाजनानां च क्षेमारोग्यतां सिद्ध्यर्थं क्षेमस्थैर्य वीर्यविजय आयुः आरोग्यम् ऐश्वर्याणाम् अवाप्तर्थं सर्वारिष्टनिवृद्धिद्वारा सर्वाभीष्टसिद्ध्यर्थं समस्त मंगलावाप्तर्थं श्री वल्लीदेवसेना समेत शिवसुब्रह्मण्येश्वरस्वामिन् कृपाकटाक्ष वीक्षणेन महताम् ऐश्वर्याणाम् अवाप्तर्थं समस्त मंगलावाप्तर्थं
श्री वल्लीदेवसेना समेत शिवसुब्रह्मण्येश्वर स्वामिन् विभूति अनुभूति प्राप्त्यर्थं लोके स्थित समस्त द्विपदां चतुष्पदाञ्च प्राणीनां शुभजीवन प्राप्त्यर्थं सर्वेषां क्षेमारोग्यता सिद्ध्यर्थम् अत्र करिष्यमाणस्य महाकुम्भाभिषेक महाशान्तिवैभवे कर्मारम्भदिन सायन्धनीय विशेषतः अस्मिन् ग्रामरक्षार्थं दुर्भिक्षनिवृत्तिद्वारा सुभिक्षप्राप्त्यर्थं ग्रामशान्ति प्रवेशबलि अष्टबल्यादि समस्त पूजाराधनकर्मणि आरम्भादि अध्यवसानपर्यन्तम् अविघ्नेन परिसमाप्त्यर्थं प्रसन्न महागणपति आराधनं करिष्ये इति संकल्प्य अक्षदान् उत्तरतो निधाय अपौपस्पृश्याम्। आदिशैव महाप्राज्ञ मन्त्रतन्त्रविशारद कर्तव्यं सावधानेन मन्त्रेण सुपवीक्षण मन्त्रहीनं न कुर्वीत यथा शास्त्रानुमाद्गतः तदेन्द्रस्यामराबद्धां देवानां गीस्पतिर्जत तथा त्वं गुहयज्ञेऽस्मिन् आचार्योपवसुब्रत अस्मिन् सकलक्रियामपि प्रधानाचार्यस्य वर्णं करिष्ये। ओम ब्रह्मणे नमः ओम विष्णवे नमः ओम रुद्राय नमः ओम ऋग्वेदाय नमः ओम यजुर्वेदाय नमः ओम सामवेदाय नमः ओम अथर्वणवेदाय नमः ओम नादतत्वाय नमः आगमार्थं तु देवानां गमनार्थं तु रक्षसां पूर्वे गण्डारवं तत्र देवदाहुवानुलाञ्छनम् इति गण्डां नृसन्दाच्य देवताः आगताः इति संचिन्त्य देवदेवीं गन्धकुङ्कुमाक्षतैः अलङ्कृत्य शुभं भवतु कल्याणम् आरोग्यं धनसम्पदः सर्वशत्रुविनाशाय देवज्योति नमोस्तुते सर्वस्वरूपे सर्वेति सर्वशक्तिसमन्विते ऐश्वर्यं आयुरारोग्यं मङ्गलं देहि मे शुभे इति प्रार्थ्य अस्मिन्नालये लक्ष्मी कटाक्षसिद्धिर्भवतु।
दीपेयों विष्णवे नमः साज्यन्द्रवर्त संयुक्तं वन्यनायोजितं मया दीपग्रहण देवेशे त्रैलोक्यदिविरामः दिवं सन्दर्शयामि नारिकेरं मृतोऽध्यगत्रेण प्रक्षाल्य विन्दकुङ्कुमाक्षतैरङ्गत्य विघ्नराजगणेशान शिवपुत्रविनायक नारिकेरं प्रदाढ्यकं विघ्नानाम् अपहारिणे सिद्धिमहागणाधिपतये नमः नारिकेरखण्डद्वयं लाजं वरदाम्बूलं निवेदयामि मध्ये मध्ये अमृतपानीयं समर्पयामि राजाधिराजाय प्रदयदायिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पूर्णनीराजनं समर्पयामि अनायकं विनाशिदेवदैत्यकं नदासुपासुनाशकं नमामिदं विनायकं नदेधराधिभीकरं नवोदितार्कपास्वरं नमत्सुरारिनिर्जरं नदादिगावदृद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं समाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेदरोधरं वरं वरेभभद्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यजस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् திருச்சிற்றம்பலம். கும்பமாமுனியின் கரகநீர் கவிழ்த்து குளிர்மலர் நந்தனம் காத்து செம்பொன்னாட்டிறைவர் கருளிய நினது திருவருள் பெருமையை மறவேன் நம்பினார்க்கினிய அருண்மகப்பெரே நற்குணத்தோர் பெருவாழ்வே வம்பரா மலர்த்தாள் மலை முகிற்கூந்தல் வல்லபை கணேச மாமணியே அத்வைரதந்த மகிராஜ கிருதோபவீதம் ஆகண்டலாதி விபுதைரபிவந்திதாங்கி ஆபன்ன கல்பதரு மாத்ருத ஹஸ்தி ரூபம் ஆனந்தவர்தனமஹம் சிவயோர்நமாமி மகாகணபதஜே நமः அநேக கோடி பிரார்த்தனாங்க நமஸ்காராணி சமர்ப்பயாமः. श्रीं ह्रीं क्लीं ग्लां ग्लौं गं गणपतये वरवरद सर्वजनमे वसम्मानय स्वाहा महागणपतये नमः. ॐ गं गणेशाय नमः. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्. पूर्वोक्तवते सङ्कल्पविदप्रहारेण श्रीवल्लिदेवसेनासमेत शिवसुब्रह्मण्येश्वरस्वामिन् महाकुम्भाभिषेकमहाशान्तिवैभवे कर्मारम्भदिन सायन्धनीय ग्रामशान्ति पूजाराधनमङ्गलकर्मणि स्थलशुद्ध्यर्थं भूजोपहरणद्रव्यशुद्ध्यर्थं शुद्धि पुण्याविद्ये इति सङ्कल्प्य संयोज्य पराङ्मुखार्चं दत्तां वरुणकुम्भपूजां कुम्भे अस्त्रेण सम्प्रोक्ष्य ॐ आधारशक्तये नमः. अनन्तधर्मज्ञानवैराग्यैश्वर्यपङ्कजाय नमः. पङ्कजमध्ये ॐ भं वरुणाजनाय नमः. ॐ भं वरुणमूर्तये नमः. वृद्धं निष्क्रियरत्नचित्रभुवनं पाशायुधं यादश नाथं भोधमुधानमुद्घटवः चक्रञ्जनघ्रध्वजं गायद्भिर्मणिरामणीयविलसद्भोगाङ्गनागाङ्गना ऊहैरावतकं नमामि वरुणं प्राज्ञं आराज्ञाधरं. वं वरुणाय नमः. विद्यादेहाय नमः. नेत्राभ्यां नमः. तत्त्वारामि ब्रह्मणा बन्धमानस्तदाहास्ते यजमानो हवद्भिः अहेणमानो वरुणे भवद्गुरुषवं समानमायुप्रमोहि. वरुणाय नमः. ध्यायामि आवाहयामि स्थापनादिकं विधाय वरुणाय नमः. समस्तोपचारान् समर्प्य ॐ भं वरुणाय नमः. ॐ प्रहेदसे नमः. ॐ स्वरूपिणे नमः. ॐ अपाम्बतये नमः. ॐ तीर्थराजाय नमः. ॐ नदीनां पतये नमः. ॐ कृष्णशृङ्खाय नमः. ॐ वरुणाय नमः. सकलाराधनैश्वर्जितं जिह्वहाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात्.
उषधीरिव मातरः तस्मा अरङ्गमामोजश्चक्षजानजिन्वद आमोजनयधायनः ॐ भूर्भुवस्सुवः हिरण्यवर्णाचिजयः पावकायाधिजातस्य भोजास्मिन्द्रः अग्निञ्जागर्भन्दधिरे विरूपास्तानकाभस्सग्रस्यो नाभवन्तो याकापुं राजावरुणो यादिमध्ये सद्याहृदेन वाक्यं दत्मः ॐ चन्द्रणिकपञ्चमुखपञ्चरथनेत्रं श्वेतधनुपादयुगपञ्चभजगेतं शूलपविकट्कपणिभङ्गपरपाशं पिङ्गजटाजतरमजातशिवरूपं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च व्योमभ्योऽपिने व्योमरूपाय ध्रुवभ्यापिने शिवाय अनन्ताय अनादाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठसंस्थिताय निध्ययोगिने ध्यानहराय ॐ नमः शिवाय सर्वप्रभवे शिवाय ईशानमूर्धाय तत्पुरुषवक्त्राय घोरहृदयाय वामदेवगुह्याय सद्योजातमूर्तये नमो नमः तन्महेशाय विद्महे वाक्विशुद्धाय धीमहि तन्नः शिवः प्रचोदयात् वामपार्श्वे ओं विष्णवे नमः भेरी मध्ये ओं रुद्राय नमः कीलेषु ओं ब्राह्मी नमः ओं माहेश्वर्यै नमः ओं कौमार्यै नमः ओं वैष्णव्यै नमः ओं वाराह्यै नमः ओं इन्द्राण्यै नमः ओं चामुण्डायै नमः कर्मणि ओं अनन्ताय नमः ओं वासुकिने नमः ओं दक्षकाय नमः ओं कर्कोटकाय नमः ओं शङ्खवालाय नमः ओं गुलिकाय नमः ओं पद्माय नमः ओं महारत्नाय नमः दक्षिणवृत्ते ओं सूर्याय नमः वामवृत्ते ओं चन्द्राय नमः ओं नादतत्त्वाय नमः ध्यानं नादं किरीटमित्युक्तं शूलास्त्रं च जवानिघं शङ्खं चक्रं त्रिशूलाक्षं डङ्कं दण्डायुधं करैः सर्वलक्षणसंयुक्तं त्रिपादं पद्मसंस्थितं चिन्तयेन् देविकारूपं ध्यात्वा नादाकृतिं सदा इति ध्यात्वा ओं नादतत्त्वाय नमः आवाह्य सम्भवज्य नैवेद्यधूपदीपाद्यं दत्त्वा ततः गुरुः कीलम् अस्त्रेण संगृह्य ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् व्योमक्षिति सर्गदलस्थितानां हिताय पातालनिवासिनां च विनाशहेतोऽसुरविद्विषां च विरेमकं सम्प्रति ताडयामि इति एकवारं सन्ताड्य ओं इदं विष्णुर्विचक्रमे त्रेदानि दधेपदं समूढमस्य भागमुसुरे सकलभुवनभूतिं ख्यादयित्वा पुरस्तात् तदनु मृगविहङ्गप्राणिनामुत्सवाय अनुदिनमनुकाङ्क्षीमुत्सवारम्भवेदीं हिमगिरिवरकन्यां शासनात्ताडयामि इति द्विवारं सन्ताढ्य ॐ ब्रह्मयज्ञानं प्रथमं पुरस्तात् द्विषेमदस्सुरुचो वेन आवः स बुद्धियागुपमास्य वेट्टासदस्य यो निवसदस्य विवः ब्रह्मेन्द्रनारायणरुद्रमूर्तिं स्मृत्वा मुनिः संस्कृतसस्य वृद्ध्यै चतुष्पदां च द्विपदां विभूत्यै विरीमहं सम्प्रति ताडयामि इति द्विवारं सम्भाष्य ततः मानसि विभाव्य तस्य हस्ते पुष्पं दत्त्वा तेन भेरीं पूजयित्वा भेरीं दक्षिणस्कन्धे समारोप्य उदन्मुखो वाद्यगो भेरीं ताडयति घोषयते पशुपते आगच्छन्तु हरद्विजा गजमुखस्तद्धारवृद्धेक्षमाः श्रीपद्मोद्भव भारती प्रभृतयते छण्डाज्ञया
Ayana Trayavara
शिवतः शिवं हतोवते धनुः शिवाशरभ्याजातपतयानो रुद्रमृणय याते रुद्रशिवा तनोर्घोरापादकाशिनी तया हस्तनुभाषन्तमया गिरिशन्ता पिशाकशीः यामि शुङ्गिरिषन्दहस्ते विकर्षस्तवे शिवां गिरित्रदां गुरुमाहि पुंसेत्पुरुषं जगत् शिवेन वशसात्वा गिरिशाच्चावदामसि यथा नः सर्वमिध्यगतयस्महुं सुमना असद् अध्यवोचसति वक्त्रास्मे कृत्तिश्च मे मदिश्च मे सुमदिश्च मे छञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे वहश्च मे द्रविणञ्च मे जन्ताच मे दत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे क्षीरञ्च मे नयश्च मरधञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुष्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शूजाच मे सुधिनञ्च मे ऊर्ध्व मे चूर्णुदाच मे पयश्च मे रसश्च मे कृदञ्च मे मधुच मे शक्तिश्च मे शवीरिश्च मे घृतिश्च मे वृक्षिश्च मे जैध्वञ्च मे उद्भिद्यञ्च मे रजिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विपुच मे प्रभुज मे बभुज मे भूजश्च मे पूर्णञ्च मे पूर्णधरञ्च मे शिथिश्च मे पूयमाश्च मे अन्नञ्च मे दुश्च मे व्रीहयश्च मे जवाश्च मे माषाश्च मे तिलाश्च मे मुद्धाश्च मे कल्भाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्घवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अस्माच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यच्च मे शीतञ्च मे प्रभुश्च मे श्यामञ्च मे लोकञ्च मे अग्निश्च महावश्च मे वीरुरञ्च महोषधयश्च मे कृष्णपश्चञ्च मे कृष्णपश्चञ्च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्त विद्धञ्च मे विद्धिश्च मे भूतञ्च मे भूतिश्च मे वशुष मे वसतिश्च मे कर्मच मे शक्तिश्च मे अन्तश्च मे हेमश्च मे दिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविनगर्भिश्च मे वेदिश्च मे दित्याश्च मे दुजश्च मे शपथाश्च मे सुगोश्च मे यज्ञेन कल्पना यज्ञेन कल्पना यज्ञेन कल्पना गुंसच्च मे अर्थाशत्वारि गुंसच्च मे वायश्च प्रसवश्च विजश्च कृतश्च सुभद्रमोत्था ममोपात्त समस्त दुरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थम अस्यां वत्समानायां पुण्यसुभदितौ ग्रामसौन्द्याख्य कर्ममहमध्यः करिष्ये दर्भान्निरस्य अपोपस्पृश्य अस्त्रराजं सम्बोध्य ओमस्त्रेण सम्प्रोक्ष ओम अनन्ताय नमः गुं धर्माय नमः गुं ज्ञानाय नमः गुं वैराग्याय नमः गुं ऐश्वर्याय नमः गुं पद्माय नमः ओम गुहास्त्रासनाय नमः गुं गुहास्त्रमूर्तये नमः असुरहरणशस्त्रं शक्तिमामण्डिताग्रम् पूर्वद्वारम् अस्त्रेण सम्प्रोक्ष्य कवचेन अवकुण्ठ्य द्वार उत्तरकुम्भे ओम असुरासनाय नमः गोमसुरमूर्तये नमः कृष्णवर्णं ज्वलत्केशं वक्रदन्तं महाबलं सर्वाभरणसंयुक्तम् असुरेशं यजेद्बुधः इति ध्यात्वा बाह्यसम्भोज्य दक्षिणद्वारम् अस्त्रेण सम्प्रोक्ष्य कवचेन वकुण्ठ्य द्वारपूर्वकुम्भे ओम हां राक्षसासनाय नमः गों राक्षसमूर्तये नमः धूम्रवर्णं महाकायं सुदमृतं शूरधारिणम् उग्रनेत्रं भीमरूपं राक्षसेन्द्रं यजेद्बुधः इति ध्यात्वा बाह्यसम्भोज्य उत्तरद्वारम् अस्त्रेण सम्प्रोक्ष्य कवचेन वकुण्ठ्य द्वारपश्चिमकुम्भे ओम पिशाचासनाय नमः गों पिशाचमूर्तये नमः श्यामवर्णं शूर्पदन्तं शूलहस्तं भयङ्करं रक्तमांसारसं क्रूरं पिशाचेन्द्रं यजेद्गुरुः इति ध्यात्वा आवाह्य सम्भोज्य पश्चिमद्वारमस्त्रेण सम्प्रोक्ष्य कवचेन वकुण्ठ्य द्वारदक्षिणकुम्भे ओम ब्रह्मराक्षसासनाय नमः गों ब्रह्मराक्षसमूर्तये नमः नीलवर्णं जडायुक्तं व्याळयज्ञोपवेदिनम् उग्ररूपं सुदंशं स्यादेध्यायेद्वै ब्रह्मराक्षसम् इति ध्यात्वा बाह्यसम्भोज्य स्वस्वनाम्नां बलिं क्षिपेत् ओम राक्षसाय स्वाहा
ఓం అసురాయ స్వాహ నమః ఓం వాసుదాసరమూర్తయే నమః పంచవగ్రం మహాఘోరం దశభాగం త్రిలోచనం వికృతం భాస్వరం చోగ్రం కృష్ణపింగోర్ధ్వకేశకం కట్కకేటకనారాజం ధనుస్సూత్రంగమండలం శక్తిం త్రిశూలం పరశుం బ్రహ్మదండకరాన్వితం ధ్యాత్వా వాసుపదం దేవం సాంగం సంభూజయేద్బుధః ఇదే ధ్యాత్వా ఓం శ్లీం ఫం సుం పట్ వాసుదాస్రాయుహం పట్ నమః ఓం విద్యాదేహాయ నమః ఓం నేత్రేభ్యో నమః ఆవాహ్య సంభోజ్య వర్ధన్యాం ఓం పాశుపదాసరశక్త్యాసనాయ నమః ఓం పాశుపదాసరశక్తిమూర్తయే నమః రక్తవర్ణాం జ్వలత్కేశాం ఖడ్గకీలకధారిణీం ధ్యాత్వా చాతురేశ్వరీం దేవీం గంధపుష్పాదినాచికేద్ ఇదే ధ్యాత్వా ఓం పాశుపదాసరశక్తయో హుం పట్ నమః ఇత్యావాహ్య సంభోజ్య ఓం హృదయాయ నమః ఓం శిరసే నమః ఓం శిఖాయై నమః కవచాయ నమః నేత్రేభ్యో నమస్రాయ నమః వరదాంబూరాదిగంజనివేద్య నీరాజనం దర్శయేతే భైరవాసనాయ నమః ఓం బడగభైరవమూర్తయే నమః కరకలితకపాలకుండలేదండపాణిస్తరుణతిమిరనీలం వ్యాళయజ్ఞోపవీదః కృతసమయసపర్యో విఘ్నవిచ్ఛేదదక్షः జయతు పటకనాథసిద్ధిదసాధకానాం ఇదే ధ్యాత్వా ఓం హ్రౌం ఓం విద్యాదేహాయ నమః ఓం హ్రౌం ఓం నేత్రేభ్యో నమః ఆవాహ్య సంబోధ్య ఓం హ్రం శ్రీం హ్రీం హ్రం హ్రీం అంబడుగాయ హంసాం సాపదుద్ధారణాయ గురు బడుగాయ హ్రీం క్షేత్రపాలాయ నమః ఓం హ్రౌం మిత్యావాహ్య అథ ప్రథమావరణే ఓం హ్రోం ఓం ఈశానమూర్ధాయ నమః ఓం హ్రీం హ్రీం తత్పురవక్త్రాయ నమః ఓం హ్రుం హ్రుం అఘోరహృదయాయ నమః ఓం హ్రీం బింబామదేవుషాయ నమః ఓం బ్రహ్మం సద్యోజాతమూర్తయే నమః ఓం రాం వాం హృదయాయ నమః హ్రీం భీం శిరసే స్వాహ ఓం హ్రోం ఓం శిఖాయ విషణోం హ్రైం ఐం కవచాయ ఓం హ్రౌం ఓం నేత్రేభ్యో ఓం సహస్రాయ ప్రసంబోధ్య ద్వితీయావరణే ఓం హ్రౌం కాలాగ్నిరుద్రవడ్గభైరవాయ నమః ఓం హ్రౌం కరాళవడ్గభైరవాయ నమః ఓం సంహారవడ్గభైరవాయ నమః ఓం అఘోరాగ్నివడ్గభైరవాయ నమః ఓం సింహనాథవడ్గభైరవాయ నమః ఓం ఆనందవడ్గభైరవాయ నమః ఓం సర్వసంహారవడ్గభైరవాయ నమః ఓం ప్రచండవడ్గభైరవాయ నమః ఓం ఉగ్రచండవడ్గభైరవాయ నమః ఓం క్రూరచండవడ్గభైరవాయ నమః ఓం సహస్రేణ సంప్రోక్ష ఓం అనంతాయ నమః ఓం ధర్మాయ నమః ఓం జ్ఞానాయ నమః ఓం వైరాగ్యాయ నమః ఓం ఐశ్వర్యాయ నమః ఓం పద్మాయ నమః ఓం ఆపదుద్ధారణవడ్గభైరవాసనాయ నమః ఓం ఆపదుద్ధారణవడ్గభైరవమూర్తయే నమః కరకలితకపాలకుండలేదండపాణిస్తరుణతిమిరనీలం వ్యాళయజ్ఞోపవీదః కృతసమయసపర్యో విఘ్నవిచ్ఛేదదక్షో జయతు పటకనాథసిద్ధిదసాధకానాం ఇదే ధ్యాత్వా ఓం హ్రౌం ఓం విద్యాదేహాయ నమః ఓం హ్రౌం ఓం నేత్రేభ్యో నమః ఇదే ప్రసంబోధ్య తస్య పార్శ్వే ఓం మనోన్మన్యాసనాయ నమః ఓం మనోన్మనీమూర్తయే నమః రక్తవర్ణోజ్వలాంజైవ శుక్లవస్త్రేణ వేక్షితాం సర్వాభరణ स्वाहा गोम क्रोधन वर्गभैरवाय स्वाहा गोम उन्मत्त वर्गभैरवाय स्वाहा गोम कपार वर्गभैरवाय स्वाहा भीषण वर्गभैरवाय स्वाहा संहार वर्गभैरवाय स्वाहा ओम ब्राह्मी वर्गाय सिंहनादाय स्वाहा गोम माहेश्वरी वर्गाय करालाय स्वाहा गोम कौमारी वर्गाय दक्षिणे स्वाहा गोम वैष्णवी वर्गाय कालाक्षुद्राय स्वाहा वाराही वर्गाय भैमनाथनाय स्वाहा माहेन्द्री वर्गाय भीमरुद्राय स्वाहा गोम चामुंडी वर्गाय अट्टहासाय
सोमाय सोम गौरविद्याय सोम वामदेव्याय सोम सत्यो जातमूर्तये स्वाहा गोमृत्याय सोम श्रुते स्वाहा शिवाय स्वाहा ओम कवचाय स्वाहा ओम नेत्रेभ्यः स्वाहा ओम अस्राय स्वाहा ओम कालाग्निरुद्रवडकभैरवाय स्वाहा ओम कराडवडकभैरवाय स्वाहा ओम संहारवडकभैरवाय स्वाहा ओम अघोराग्निवडकभैरवाय संपाद होमार्थम एकाहुतिं विधाय ओम कूष्माण्डपदवे स्वाहा खड्गपुरदोनिदाय काली काली वज्रेश्वरी लोकदत्ताय नमः ओम वागीश्वरी ब्रह्माभ्यां नमः ओम लक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां नमः इति सम्पूज्य वरदाम्बूलनिवेद्य नीराजनं दर्शयेत् उद्धारणाय सर्वरक्षाकराय सर्वविनाशाय सर्वमृत्युविनाशाय तामज्जुर्विनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय सम्यस्तम्भ्य मोहे मोहे चेदि चेदि जुरुजुरुबुरुबुरु सर्वप्राणीन रक्ष रक्ष सर्वदुष्टं प्राणीन भक्ष भक्ष डं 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 इमं ह्रीं हृदग्न भक्ष भक्ष स्वाहा वैभवे पूर्वाङ्गक्रियाकाले अस्मिन् ग्रामरक्षार्थं दुर्भिक्षनिवृत्तिद्वारा सुभिक्षप्राप्त्यर्थं सर्वारिष्टनिवृत्तिद्वारा सर्वाभीष्टसिद्ध्यर्थं प्रवेशवल्याप्य कर्म करिष्येति सङ्कल्प्य
ओम कुंभीयस्त्रेण संप्रोक्ष्य आधारशक्तये नमः आनन्दधर्मज्ञानवीराचीश्वरपङ्कजाय नमः ओम महालक्ष्म्यासनाय नमः महालक्ष्मीमूर्तये नमः वामदक्षिणहस्ताभ्यां ददति श्रीफलाम्भुजे हेमाभां सकटेभाभ्यां विलाभ्यमानां महादेवीम् ओम महालक्ष्मीम्बिकायै नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीः यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानकम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये सीमादेवीक्षुपदां तां सोऽस्मितां हिरण्यप्राकारामार्तां ज्वलन्ति वृत्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामितोपह्वये श्रियं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवयुक्तां धारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपशोदिजादोपनस्पतिस्तववृक्षोदबिल्वः तस्य फलानि तपशालबन्धुमायान्धराजाक्षभाख्या लक्ष्मीः उपैदुमां देवसः कीर्तिश्रमणिनाथः प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे बुद्धिपाशामलां ज्येष्ठामलक्ष्मीं मारयाम्यहम् अभूतिमहमत्तिं च सर्वान् गन्धद्वारान्दुरादृशां नित्यपुष्टां गिरीशिनीः ईश्वरीं सर्वनमो भगवत्यै महालक्ष्मी सर्वशक्तिप्रदे स्वाहा इति शुद्धान्नेन बलिं दत्त्वा जलत्पावनेत्रकान् पुष्पकेशान् रक्तवर्णान् यक्षाध्यायेत् गुरुत्तमः यक्षाय महावाक्यरक्तान्नादिरक्तपुष्पैः कुङ्कुममिश्रजलैः कूष्माण्डकण्ठयुक्तः ज्वालासमन्वितः बलिमादाय ओम नमो भगवद्भ्यो ज्वलन्नेत्रेभ्यो दंसाकरालवदनेभ्यो ऊर्ध्वकेशेभ्यो रक्तवर्णेभ्यो महाबलपराक्रमेभ्यो चक्षेभ्यो बलिप्रयच्छ ओम जक्षाय स्वाहा जक्षाय स्वाहा जक्षाय स्वाहा इति तर्पणत्रयं विधाय महदासुरा रक्षाहुं सिप्पिषाक्षेक्षयन्ति पृथिवीमनो अन्यत्र यदो गच्छन्ति यत्रैताङ्गधन्वनः एते भूमो वसन्तोऽस्यां भूतवैराजराक्षसाः यच्छं गच्छस्ति मां कृत्वा भूमिं गृह्णामि वास्तुनः यक्षा सर्वे ज्वलन्नेत्रा महाबलपराक्रमाः पर्वताग्रं प्रगच्छत्वं क्षेत्रपालशिवाज्ञया ओ यक्षः पर्वताग्रं गच्छेत् तस्थाने ओम आधारशक्तये नमः आनन्दधर्मज्ञानवीराख्यैश्वरपङ्कजमध्ये इन्द्रासनाय नमः इन्द्रमूर्तये नमः ऐरावतगजारूढं स्वर्णवर्णं किरीटिनं सहस्रनयनं चक्रं वज्रपाणिं विभावजेदिन्द्राय नमः टीका गच्छे गच्छेच्छदिशं रक्षन्तु इन्द्रसुप्रीतो वरदो भवतु ऊर्ध्वकेशान् नीलवर्णान् महाबलान् रक्तनेत्रान् भीममुख्यान् राक्षसाख्यान् जजेद्गुरुः राक्षसाय नमः वाक्यसम्भूच्य रक्तान्नादिरक्तपुष्पैः कुङ्कुममिश्रजलैः कूष्माण्डकण्ठयुक्तः जीवज्वालासमन्वितः बलिमादाय ओम नमो भगवद्भ्यो चण्डकोपदंसाकरालवदनेभ्यो नीलवर्णेभ्यो रक्तनेत्रेभ्यो ऊर्ध्वकेशेभ्यो सर्वभयङ्करेभ्यो राक्षसेभ्यो बलिं प्रयच्छ स्वाहा तर्पणत्रयं विधाय राक्षसाय स्वाहा राक्षसाय स्वाहा राक्षसाय स्वाहा अपहदासुरा रक्षाहुं सिप्पिषाक्षेक्षयन्ति पृथिवीमनो अन्यत्रेदो गच्छन्ति यत्रैषाङ्गधन्वनः ओम इमे भूमो वसन्तोऽस्यां भूतवैशासराक्षसाः स्वेच्छं गच्छन्ति मां त्यक्त्वा भूमिं गृह्णामि वास्तुनः राक्षसा सर्वे रक्तनेत्रा नीलवर्णा महाबला पर्वताग्रं प्रगच्छत्वं क्षेत्रपालशिवाज्ञया वो राक्षसः पर्वताग्रं गच्छेत् तस्थाने ओम अग्नियासनाय नमः अग्निमूर्तये नमः ओम रक्तनेत्रं सभारूढं नीलोत्पलदर्प्रभं कृपाणपाणिरोक्षं विबन्धं राक्षसेश्वरं भो अग्नित्वजातस्यां दिशि विघ्नप्रहान्दये सावधानेन झाकान्तं जावश्रेयं गुहाज्ञया निरुधय अग्नये नमः सकलाराधनैश्वर्चितम्
स्तंभय मोहय मोहय चेदय चेदय सर्वप्राणीन् रक्ष रक्ष सर्वदुष्टप्राणीन् भक्षय भक्षय ढं विष्ठं ढं डं भूं भूमिं बलिं गृह्ण गृह्ण भक्षय भक्षय स्वाविनाशाय ओम आधारशक्तये नमः ओम जपस्थाने ओम सर्वभूतासनाय नमः सर्वभूतमूर्तये नमः मेघरूपाण्डुं रवन्नान् महाबलपराक्रमान् रक्तनेत्राञ्जलत्केशान् भूतान् ध्यायेत् तथा बुधः ओम सर्वभूताय नमः वाक्यसम्भूत रक्तान्नादि रक्तपुष्पैः कुङ्कुममिश्रजलैः कूष्माण्डकण्डयुक्तः दीपज्वालासमन्वितः बलिमाधाय नमो भगवद्भ्यो मेघतुल्येभ्यो महाबलपराक्रमेभ्यो धूम्रवर्णेभ्यो लोकभयङ्करेभ्यो सर्वभूतेभ्यो बलिं प्रयच्छ स्वाहा मन्त्रेण दर्पणत्रयं कृत्वा ॐ सर्वभूताय स्वाहा सर्वभूताय स्वाहा सर्वभूताय स्वाहा अपहतासुरा रक्षाहुं सिप्पिषाशेक्ष्यन्धि पृथिवीमनो अन्यत्रेदो गच्छन् द्विषत्रेषाङ्गधम्मनः इमे भूमो वसन्धोऽस्यां भूतपैशासराक्षसाः स्वेच्छं गच्छत्ति मां त्यक्त्वा भूमिं गृह्णामि वास्तुनः हे भूता दीर्घरूपा च मेघतुल्या महाबला पितृस्थानं प्रगच्छत्वं क्षेत्रपालशिवाज्ञया भो सर्वभूतः पितृस्थानं गच्छेत् तस्थाने आधारशक्तये नमः नन्दधर्मज्ञानवैराग्येश्वरपङ्कजमध्ये जमासनाय नमः जममूर्तये नमः कृतान्तं महिषारूढं दण्डहस्तं भजानकं कालपाशधरं गृष्टं ध्यायेत् दक्षिणदिक्पदिं यमाय नमः एकागच्छगत्तित्रिशं रक्षन्तु भोवो यमत्वजातस्यां दिशि विघ्नप्रशान्तये सावधानेन जागान्तं जावत्श्रेयं गुहाज्ञया ओम ह्रां ह्रीं स्मरूं वडुगाय अवरुद्धारणाय सर्वरक्षकराय सर्वभयविनाशाय सर्वमृत्युविनाशाय तापज्वरशीतज्वरविनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय स्तम्भय मोहय मोहय चेदय चेदय चुरु चुरु मुरु मुरु सर्वप्राणीन् रक्ष रक्ष सर्वदुष्टप्राणीन् भक्ष भक्षटम् महापिशाचमूर्तये नमः कृशोदरान् दीर्घरूपान् नीलवर्णान् महाबलान् ज्वलन्नेत्राञ्जलत्केशान् एवं ध्यायेत् पिशाचकान् पिशाचाय नमः वाक्यसम्भूच्य रक्तान्नादि रक्तपुष्पैः कुङ्कुममिश्रजलैः कूष्माण्डकण्डयुक्तः दीपज्वालासमन्वितः बलिमाधाय ओं नमो भगवद्भ्यो सर्वपिशाचेभ्यो कृशेधरेभ्यो दीर्घरूपेभ्यो ऊर्ध्वकेशेभ्यो कृष्णवर्णेभ्यो ज्वलन्नेत्रेभ्यो बलिं प्रयच्छ स्वाहा ओं पिशाचाय स्वाहा पिशाचाय स्वाहा पिशाचाय स्वाहा अपहतासुरा रक्षाहुं दिक्पिशाचेक्षयन्धि पृथिवीमनो अन्यत्रेदो गच्छन् द्विजत्रेषाङ्गधन्मनः एते भूमो वसन्धोऽस्यां भूतपैशाचराक्षसाः स्वेच्छं गच्छत्ति मां त्यक्त्वा भूमिं गृह्णामि वास्तुनः हे पिशाचा महाक्रूरा दीर्घरूपा कृशोधराः वनमध्ये तु गच्छत्वं क्षेत्रपालशिवाज्ञया वो पिशाचः वनमध्ये गच्छेत् तस्थाने ॐ आधारशक्तये नमानन्दधर्मणे ज्ञानवैराग्येश्वरपङ्कजमध्ये निरुध्यासना नमः निरुतिमूर्तये नमः रक्त ॐ निर्धये नमः अवाक्यसम्पूज्य ॐ भो निर्दित्वदारस्यां दिशि विघ्नप्रशान्तये सावधानेन जाहान्तं जावश्रेयं गुहाज्ञया निर्धये नमः सकलाराधनेश्वर्चितम् ओं ह्रां ह्रीं स्मरूं वडुगाय अवरुद्धारणाय सर्वरक्षकराय सर्वाभयविनाशाय सर्वमृत्युविनाशाय तापज्वरशीतज्वरविनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय स्तम्भय मोहय मोगे चेदय चेदय चुरु चुरु मुरु मुरु सर्वप्राणीन् रक्ष रक्ष सर्वदुष्टप्राणीन् भक्षय भक्षय ढं वरुणस्थाने ओं ब्रह्मराक्षसासनाय नमः ब्रह्मराक्षसमूर्तये नमः दंसाकरालवदनान् ज्वलत्पावकनेत्रकान् भयङ्करज्वलत्केशान् ब्रह्मराक्षसान् जयेत् ब्रह्मराक्षसाय नमः वाक्यसम्भूत रक्तानाथ रक्तपुष्पैः कुङ्कुममिश्रजलैः कूष्माण्डकण्डयुक्तः दीपज्वालासमन्वितः बलिमाधाय ॐ नमो भगवद्भ्यो महादीर्घरूपेभ्यो दीर्घदंश्रेभ्यो मेघवर्णेभ्यो रक्तनेत्रेभ्यो जलत्केशेभ्यो ब्रह्मराक्षसेभ्यो बलिं प्रयच्छ स्वाहा ब्रह्मराक्षसाय स्वाहा अपहतासुरा रक्षाहुं दिक्पिशाचेक्षयन्धि पृथिवीमनो अन्यत्रेदो गच्छन् द्विजत्रेषाङ्गधन्मनः एते भूमो वसन्धोऽस्यां भूतपैशाचराक्षसाः स्वेच्छं गच्छत्ति मां त्यक्त्वा भूमिं गृह्णामि वास्तुनः हे ब्रह्मराक्षसाः सर्वे दीर्घदंश्रामहोदराः नदीतीरे प्रगच्छत्वं क्षेत्रपालशिवाज्ञया वो ब्रह्मराक्षसः नदीतीरे गच्छेत् तस्थाने आधारशक्तये नमः नन्दधर्मज्ञानवैराग्येश्वरपङ्कजमध्ये ॐ वरुणासनाय नमः वरुणमूर्तये नमः नागपाशधरं कृष्णं रत्नोगद्विधिविग्रहं राङ्गदबलं ध्यायेत् वरुणं महाराजनं भोगो वर्णध्वजादस्यां दिशि विघ्नप्रशान्तये
सावधानेन जागान्तं जावत्रेयं गुहाज्ञया वडुगायावरुद्धारणाय सर्वरक्षकराय सर्वभयविनाशाय सर्वमृत्युविनाशाय तापस्विरचिदचिदविनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय स्तम्भय मोहय मोहय चेदय चेदय चुरुचुरु मुरुमुरु सर्वप्राणीन् रक्ष रक्ष सर्वदुष्टप्राणीन् भक्षे भक्षे डं टं धं धं हुं भूमिहं वायुत्ताने काल्यासनाय नमः कालीमूर्तये नमः चण्डप्रचण्डरूपाढ्या कृष्णवर्णा महाबला चन्द्राकरालवदना काली चन्द्राजयेद्गुरुः काली महावाक्यम्भूतरक्तानाभिरक्तपुष्पैः पूर्वमित्रजलैः काण्डकण्ठयुक्तः दीपज्वालासमस्तः बलिनादाय ॐ नमो भगवत्याः चण्डप्रचण्डशूलकपालनीलवर्णभद्राकरालवदनाग्रनेत्राभ्यः महाकालिकाभ्यः बलिं प्रयच्छ स्वाहा काली स्वाहा काली स्वाहा काली स्वाहा महदासुरारक्षाहुष्टिपिशारे क्षयं मनो अन्यत्वेदोरक्षैराङ्गधन्मनः इमे भूमो वसन्तोत्यां भूतपरिसागरास्वाः भूमिं कृष्णामिवारविग्रहः एकाल्याचण्डशूलानि कपालविलसत्कराः वनमध्यानि गच्छत्वं क्षेत्रपालशिवाज्ञया ओ कालिः वनमध्ये गच्छेत् सप्ताने ॐ वायुवासनाय नमः वायुमूर्तये नमः आवीनं हरिदच्चाजं विलोलत्कृतारभूतस्य भूतानां हरिणस्तं समीरणं वायवे नमः वाक्यभोगोवायुत्सारस्यां श्रीविष्णुप्रसादये सावधानेन जागान्तं यावत्रेयं गुहाज्ञया ओम वडुगायावरुद्धारणाय सर्वरक्षकराय सर्वविनाशाय सर्वमृत्युविनाशाय तापस्विनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय स्तम्भय मोहय मोहय चेदय चेदय ओम चरल्यासनाय नमः चरलिमूर्तये नमः त्रिमुख्याधीकरूपिण्यः रक्तवर्णा महाबलाः दंसाकरालवदनाः चरल्यास्तान् भुजयेद्गुरुः चरल्ली महावाक्यसम्पूज्य रक्तान्नादरक्तपुष्पैः कुसुममित्रजलैः कूष्माण्डगन्धयुक्तः दीपज्वालासमन्वितः बलिमादाय ॐ नमो भगवद्भ्यो द्विमुखेभ्यः दीर्घरूपिणीभ्यः क्रूरदंसाभ्यः रक्तनेत्राभ्यः जलत्केशाभ्यः दंसाकरालभृगुटीवदनाभ्यः रक्तवर्णाभ्यः चरलीभ्यः बलिं प्रयच्छ स्वाहा चरल्ली स्वाहा चरल्ली स्वाहा चरल्ली स्वाहा बहतासुरारक्षाहुं दिक्पिशाशेक्षयन्ति पृथिवीमनो अन्यत्रेदो गच्छन्ति यत्रैषाङ्गधन्मनः इमे भूमो वसन्तोऽस्यां भूतपैशासराक्षराः येच्छं गच्छत्तिमां त्यक्त्वा भूमिं गृह्णामि वास्तुनः केशरल्यादिकरूपातिमिकी क्रूरदंसकाः शून्यस्थानानि गच्छत्वं क्षेत्रपालशिवाज्ञया ओ सरलिः शून्यस्थानं गच्छेत् तत्स्थाने ॐ आधारशक्तिर्मानन्दधर्मज्ञानवैराग्यैश्वर्यपङ्कजमध्ये कुबेरासनानमाकुबेरमूर्तये नमः यक्षं शुक्लनिभाकारं ईश्वरप्रियविग्रहम् अश्वारूढं गदाहस्तं धनेशम् अम्बुजास्यहं कुबेराय नमः भोगो कुबेरत्वजातस्यां विधिविघ्नप्रशान्तये सावधानेन जागान्तं यावत्वेयं गुहाज्ञया ॐ ह्रां ह्रीं श्रूं वडुगायावरुद्धारणाय सर्वरक्षकराय सर्वभयविनाशाय सर्वमृत्युविनाशाय तापस्विरचिदच्युनविनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय स्तम्भय मोहय मोहय चेदय चेदय चुरुचुरु मुरुमुरु सर्वप्राणीन् रक्ष रक्ष सर्वदुष्टप्राणीन् रूपान् जटामकुरनग्नगान् स्वानवागनमारूढान् भैरवेशान् जिजेद्बुधः भैरवाय नमः वाक्यसम्पूज्य रक्तान्नादि रक्तपुष्पैः कुङ्कुममिश्रजलैः पुष्पाण्डकण्डयुक्तः दीपज्वालासमन्वितः बलिमादाय ॐ नमो भगवत्याः वडुकादिभैरवेभ्यो रक्तवर्णेभ्यो जटामकुटेभ्यो स्वानवागनेभ्यो महाफलपराक्रमेभ्यो भैरवेभ्यो बलिं प्रयच्छ स्वाहा ओम वडुकभैरवाय स्वाहा वडुकभैरवाय स्वाहा वडुकभैरवाय स्वाहा पहतासुरारक्षाहुं दिक्पिशाशेक्षयन्ति पृथिवीमनो अन्यत्रेदो गच्छन्ति यत्रैषाङ्गधन्मनः इमे भूमो वसन्तोऽस्यां भूतपैशासराक्षराः स्वेच्छं गच्छत्तिमां त्यक्त्वा भूमिं गृह्णामि वास्तुनः गोक्षेत्रपालपैशाच असुरान् ब्रह्मराक्षसान् क्रूरसत्त्वान् समुत्सार्य सादभ्यं
सावधानतः पडुकाय नमः श्मशानस्थानं गच्छेत् ॐ ईशानासनाय नमः ईशानमूर्तये नमः ईशानं वृषभारूढं त्रिशूलभ्यालधारिणं शरच्चन्द्रवदानं यच्चन्द्रमौलिं त्रिलोचनम् ईशानाय नमः इगागच्छतिष्ठदिशं रक्षन्तो भोभो ईशानस्य च हदस्यां दिशि विघ्नप्रशान्तयेत् सावधानेन जागान्तं यावत्रेयम् उपाज्ञया राम ह्रीं स्मृं मृगाय वरुद्धारणाय सर्वरक्षकराय सर्वभयविनाशाय सर्वव्याधिविनाशाय सर्वमृत्युविनाशाय तापज्जुरधीतज्जुरविनाशाय सर्वव्याधिविनाशाय सर्वपुत्रलाभाय स्तम्भय मोहय चेदय चुरुचुरु मुरुमुरु सर्वप्राणीन् रक्ष